राधे राधे जी। निर्जला एकादशी की आपको हार्दिक शुभकामनाएं। मैं हूं कात्यायनी और स्वागत करती हूं आपका पवित्र वचन यूट्यूब चैनल में। लोक पालन करता भगवान श्री हरि विष्णु जी को प्रसन्न करने का सबसे दुर्लभ मार्ग है एकादशी का व्रत। निर्जला एकादशी को सभी एकादशियों में से महान और कठिन भी माना गया है। इस एकादशी के व्रत को करने से मिलता है पूरे साल के 24 या उस साल मलमास या अधिक मास पड़ने से 26 एकादशियों का पुण्य फल। निर्जला एकादशी व्रत के प्रभाव से मनुष्य को दीर्घ आयु व आरोग्य और अंतकाल में मोक्ष की प्राप्ति होती है। भगवान श्री हरि विष्णु जी करुणा मूर्ति हैं, इसीलिए जो भी भक्त सच्चे मन से इस व्रत को करता है, भगवान जी उसके सारे पापों का नाश कर देते हैं। एकादशी के दिन व्रती उपवास रखता है और रात्रि को भगवान के स्मरण में जागरण करता है। ऐसे में भगवान विष्णु जी के पूजन में श्री विष्णु सहस्त्र नाम का पाठ या श्रवण अवश्य किया जाता है। विष्णु सहस्त्र नाम भगवान श्री हरि विष्णु जी के 1000 नामों से युक्त एक प्रमुख स्तोत्र है। इसके अलग अलग संस्करण हमें महाभारत, पद्म पुराण व मत्स्य पुराण में उपलब्ध हैं। स्तोत्र में दिया गया प्रत्येक नाम श्री विष्णु जी के अनगिनत गुणों में से कुछ को सूचित करता है। इस महान स्तोत्र के रचयिता हैं भीष्म पितामह जी। महाभारत में अनुशासन पर्व के 139वें अध्याय के अनुसार कुरुक्षेत्र में बाणों की शैया पर लेटे हुए भीष्म पितामह जी ने उस समय जब राजा युधिष्ठिर जी ने उनसे पूछा कि कौन ऐसा है जो सर्वव्याप्त है और सर्वशक्तिमान है, तब उन्होंने बताया कि ऐसे महापुरुष भगवान श्री हरि विष्णु जी हैं और उनके 1000 नामों की जानकारी दी। भीष्म पितामह जी ने राजा युधिष्ठिर जी को बताया था कि हर युग में इन नामों को पढ़ने व सुनने से लाभ प्राप्त किया जा सकता है। आइए हम भी सुने महान श्री विष्णु सहस्त्रनाम स्तोत्र। ॐ विश्वं विष्णुः वषट्कारो भूतभव्य भवत प्रभुः भूतकृत भूतभृतभावो भूतात्मा भूतभावनः भूतात्मा परमात्मा च मुक्तानां परमं गतिः अव्ययः पुरुष साक्षी क्षेत्रज्ञो अक्षर एव च योगो योगविदां नेता प्रधानपुरुषेश्वरः नारसिंहवपुः श्रीमान् केशवः पुरुषोत्तमः सर्वः शर्वः शिवः स्थाणुः भूतादिः निधिः अव्ययः सम्भवो भावनो भर्ता प्रभवः प्रभुः ईश्वरः स्वयंभुः शम्भुः आदित्यः पुष्कराक्षो महास्वनः अनादिनिधनो धाता विधाता धातुरुत्तमः अप्रमेयो ऋषिकेशः पद्मनाभो अमरप्रभुः विश्वकर्मा मनुस्तवष्टा स्थविष्ठः स्थविरो ध्रुवः अग्राह्यः शाश्वतः कृष्णो लोहिताक्षः प्रतर्दनः प्रभूतः त्रिककुबधाम पवित्रं मङ्गलं परम् ईशानः प्राणद प्राणो ज्येष्ठः श्रेष्ठः प्रजापतिः हिरण्यगर्भो भूगर्भो माधवो मधुसूदनः ईश्वरो विक्रमी धन्वी मेधावी विक्रमः क्रमः अनुत्तमो दुराधर्षः कृतज्ञः कृतिः आत्मवान् सुरेशः शरणं शर्मा विश्वरेताः प्रजाभवः अहः संवत्सरो व्यालः प्रत्ययः सर्वदर्शनः अजः सर्वेश्वरः सिद्धः सिद्धिः सर्वादिः अच्युतः वृषाकपिः अमेयात्मा सर्वयोगविनिःसृतः वसुः वसुमनः सत्यः समात्मा सम्मितः समः अमोघः पुण्डरीकाक्षो वृषकर्मा वृषाकृतिः रुद्रो बहुशिरा बभ्रुः विश्वयोनिः शुचिश्रवाः अमृतः शाश्वतः स्थाणुः वरारोहो महातपाः। सर्वगः सर्वविद्भानुः विश्वकसेनो जनार्दनः वेदो वेदविद अव्यङ्गो वेदाङ्गो वेदवित् कविः। लोकाध्यक्षसुराध्यक्षो धर्माध्यक्षः कृताकृतः चतुरात्मा चतुर्व्यूहः चतुर्दृष्टः चतुर्भुजः। भ्राजिष्णुभोजनं भोक्ता सहिष्णुः जगदादिजः अनघो विजयो जेता विश्वयोनिः पुनर्वसुः। उपेन्द्रो वामनः प्रांशुः अमोघः शुचिः ऊर्जितः अतीन्द्रः सङ्ग्रहसर्गो घृतात्मा नियमो यमः। वेद्यो वैद्यः सदा योगी वीरः माधवो मधुः अति इन्द्रियो महामायो महोत्साहो महाबलः। महाबुद्धि महावीर्यो महाशक्तिः महाद्युतिः अनिर्देश्य वपुः श्रीमान् अमेयात्मा महादृधृक्। महेश्वासो महीभर्ता श्रीनिवासः सतां गतिः अनिरुद्धः सुरानन्दो गोविन्दो गोविदां पतिः। मरीचिः दमनो हंसः सुपर्णो भुजगोत्तमः हिरण्यनाभः सुतपाः पद्मनाभः प्रजापतिः। अमृत्युः सर्वदृक्सिंहः सनधाता सन्धिमान स्थिरः अजो दुर्मर्शनः शास्ता विश्रुतात्मा सुरारिहा। गुरुः गुरुतमो धामः सत्यः सत्यपराक्रमः निमिषो अनिमिषः स्रग्वी वाचस्पतिः उदारधिः। अग्रनहि ग्रामनिः श्रीमान् न्यायो नेता समीरनः सहस्रमूर्धा विश्वात्मा सहस्राक्षः सहस्रपात्। आवर्तनो निवृत्तात्मा संवृतः सम्प्रमर्दनः अहः संवर्तको वह्निः अनिलो धरणीधरः। सुप्रसादः प्रसन्नात्मा विश्वधृक् विश्वभुक् विभुः सत्कर्ता सकृतः साधुः जहन्नु नारायणो नरः। असंख्येयो अप्रमेयात्मा विशिष्टः शिष्टकृतशुचिः सिद्धार्थः सिद्धिसङ्कल्पः सिद्धिदः सिद्धिसाधनः। वृषाहि वृषभो विष्णुः वृषपर्वा वृषोदरः वर्धनो वर्धमानश्च विविक्तः श्रुतिसागरः। सुभुजो दुर्धरो वाग्मी महेन्द्रो वसुदो वसुः नौकरूपो बृहद्रूपः शिपिविष्टः प्रकाशनः। औजः तेजोद्युतिधरः प्रकाशात्मा प्रतापनः ऋद्धः स्पष्टाक्षरो मन्त्रः चन्द्रांशुः भास्करद्युतिः। अमृतांशुद्भवो भानुः शशबिन्दुः सुरेश्वरः औषधं जगतः सेतुः सत्यधर्मपराक्रमः। भूतभव्यभवत्नाथः पवनः पावनो अनलः कामः कामकृतकान्तः कामः कामप्रदः प्रभुः। युगादिकृतयुगावर्तो नैकमायो महाशनः अदृश्यो व्यक्तरूपश्च सहस्रजित् अनन्तजित। इष्टो विशिष्टः शिष्टेष्टः शिखण्डी नहुषो वृषः क्रोधः क्रोधकृतकर्ता विश्वबाहुः महीधरः। अच्युतः प्रथितः प्राणः प्राणदो वासवानुजः अपामनिधिरधिष्ठानम् अप्रमत्तः प्रतिष्ठितः। स्कन्दः स्कन्दधरो धुर्यो वरदो वायुवाहनः वासुदेवो बृहद्भानुः आदिदेवः पुरन्दरः। अशोकः तारणः तारः शूरः शौरिः जनेश्वरः अनुकूलः शतावर्तः पद्मी पद्मिनी भेक्षणः। पद्मनाभो अरविन्दाक्षः पद्मगर्भः शरीरभृतः महर्धिरिद्धो वृद्धात्मा महाक्षो गरुडध्वजः। अतुलः शरभो भीमः समयज्ञो हविर्हरिः सर्वलक्षणलक्षण्यो लक्ष्मीवानसमिन्तिजयः। विक्षरो रोहितो मार्गो हेतुः दामोदरः सः। महीधरो महाभागो वेगवान् अमिताशनः। उद्भव क्षोभनो देवः श्रीगर्भः परमेश्वरः। करणं कारणं कर्ता विकर्ता गहनो गुहः। व्यवसायो व्यवस्थानः संस्थानः स्थानदो ध्रुवः। पररद्वि परमस्पष्टः तुष्टः पुष्टः शुभेक्षणः। रामो विरामो विरजो मार्गो नेयो नयो अनयः। वीरः शक्तिमतां श्रेष्ठः धर्मो धर्मविदुत्तमः। वैकुण्ठः पुरुषः प्राणः प्राणदः प्रणवः पृथुः। हिरण्यगर्भः शत्रुघ्नो व्याप्तो वायुर्धोक्षजः। ऋतुः सुदर्शनः कालः परमेष्ठी परिग्रहः। उग्रः संवत्सरो दक्षो विश्रामो विश्वदक्षिणः। विस्तारः स्थावरः स्थाणुः प्रमाणं बीजमं व्ययम्। अर्थो अनर्थो महाकोशो महाभोगो महाधनः। अनिर्विण्णः स्थविष्ठो अभूर्धर्मयुपो महामखः। नक्षत्रनेमिः नक्षत्री क्षमः क्षामः समीहनः। यज्ञ इज्यो महेज्यश्च क्रतुः सत्रं सतां गतिः। सर्वदर्शी विमुक्तात्मा सर्वज्ञो ज्ञानमुत्तमम्। सुव्रतः सुमुखः सूक्ष्मः सुघोषः सुखदः सुहृतः। मनोहरो जितक्रोधो वीरबाहुर्विदारणः। स्वापनः स्ववशो व्यापी नैकात्मा नैककर्मकृत। वत्सरो वत्सलो वत्सी रत्नगर्भो धनेश्वरः। धर्मगुब धर्मकृतधर्मी सदसक्षरम् अक्षरम्। अविज्ञाता सहस्रांशुः विधाता कृतलक्षणः। गभस्तिनेमिः सत्त्वस्थः सिंहो भूतमहेश्वरः। आदिदेवो महादेवो देवेशो देवभृद्गुरुः। उत्तरो गोपतिर्गोप्ता ज्ञानगम्यः पुरातनः। शरीरभूतभृद्भोक्ता कपीन्द्रो भूरिदक्षिणः। सोमपो अमृतपः सोमः पुरुजितपुरुसत्तमः। विनयो जयः सत्यसन्धो दाशर्हः सात्वतां पतिः। जीवो विनयिता साक्षी मुकुन्दो अमितविक्रमः। अम्भो निधिरनन्तात्मा महोदधिशयो अन्तकः। अजो महार्हः स्वाभाव्यो जितामित्रः प्रमोदनः। आनन्दो नन्दनो नन्दः सत्यधर्मा त्रिविक्रमः। महर्षिः कपिलाचार्यः कृतज्ञो मेदिनीपतिः। त्रिपदस्त्रिदशाध्यक्षो महाशृङ्गः कृतान्तकृत्। महावराहो गोविन्दः सुषेणः कनकाङ्गदी। गुह्यो गम्भीरो गहनो गुप्तश्चक्रगदाधरः। वेधाः स्वाङ्गोचितः कृष्णो दृढः सङ्कर्षणो अच्युतः। वरुणो वारुणो वृक्षः पुष्कराक्षो महामनाः। भगवान् भगहानन्दी वनमाली हलायुधः। आदित्यो ज्योतिरादित्यः सहिष्णुः गतिसत्तमः। सुधन्वखण्डपरशुद्रा ऋणो द्रविणप्रदः। दिविः स्पृक् सर्वदृक् व्यासो वाचस्पतिः अयोनिजः। त्रिसामा सामगः साम निर्वाणं भेषजं भिषक। सन्न्यासकृतक्षमः शान्तो निष्ठा शान्तिः परायणम्। शुभाङ्गः शान्तिदः सृष्टा कुमुदः कुवलेशयः। गोहितो गोपतिर्गोप्ता वृषभाक्षो वृषप्रियः। अनिवर्ती निवृत्तात्मा संक्षेप्ताक्षेमकृतशिवः। श्रीवत्सवक्षाः श्रीवासः श्रीपतिः श्रीमतां वरः। श्रीदः श्रीशः श्रीनिवासः श्रीनिधिः श्रीविभावनः। श्रीधरः श्रीकरः श्रेयः श्रीमान् लोकत्रयाश्रयः। स्वक्षः स्वङ्गः शतानन्दो नन्दिज्योतिर्गणेश्वरः विजितात्मा विधेयात्मा सत्कीर्तिश्छिन्न संशयः। उदीर्णः सर्वतः चक्षुर्नीशः शाश्वतः स्थिरः। भूषयो भूषणो भूतिर्विशोकः शोकनाशनः। अर्चिष्मानर्चितः कुम्भो अर्चिष्मानर्चितः कुम्भो विशुद्धात्मा विशोधनः। अनिरुद्धो प्रतिरथः प्रद्युम्नोमितविक्रमः। कालनेमिनिहावीरः शौरिः शूरजनीश्वरः। त्रिलोकात्मा त्रिलोकेशः केशव केशिहा हरिः। कामदेवः कामपालः कामिकान्तः कृतागमः। अनिर्देश्य वपुर्विष्णुः वीरो अनन्तो धनञ्जयः। ब्रह्माण्यो ब्रह्मा कृतब्रह्मा ब्रह्मा ब्रह्मा विवर्धनः। ब्रह्माविद ब्राह्मणो ब्रह्मी ब्रह्माज्ञो ब्राह्मणप्रियः। महाक्रमो महाकर्मा महातेजा महोरगः। महाक्रतुर्महायज्वा महायज्ञो महाहविः। स्तवयः स्तवप्रियः स्तोत्रं स्तुतिः स्तोतारणप्रियः। पूर्णः पूरयिता पुण्यः पुण्यकीर्तिर्नामयः। मनोजवस्तीर्थकरो वसुरेता वसुप्रदः। वसुप्रदो वासुदेवो वसुर्वसुमनाहविः। सत्कतिः सकृतिः सत्ता सद्भूतिः सत्परायणः। शूरसेनो यदुश्रेष्ठः सन्निवासः सुयामुनः। भूतावासो वासुदेवः सर्वासुनिलयो अनलः। दर्पः दर्पदो दृप्तो दुर्धरो अथापराजितः। विश्वमूर्ति महामूर्तिः दीप्तमूर्तिः अमूर्तिमान्। अनेकमूर्तिर्व्यक्तः शतमूर्तिः शताननः। एको नैकः सवः कः किं यत्तत्पद्मनुत्तमम्। लोकबन्धुः लोकनाथो माधवो भक्तवत्सलः। सुवर्णवर्णो हेमाङ्गो वराङ्गः चन्दनाङ्गदी। वीरः विषमः शून्यो घृताशरीरचलश्चलः। अमानी मानदो मान्यो लोकस्वामी त्रिलोकदृक्। सुमेधा मेधजो धन्यः सत्यमेधाधराधरः। तेजो वृषोद्युतिधरः सर्वशस्त्रभृतां वरः। प्रग्रहो निग्रहो व्यग्रो नैकशृङ्गो गदाग्रजः। चतुर्मूर्तिः चतुर्बाहु चतुर्व्यूहः चतुर्गतिः। चतुरात्मा चतुर्भावः चतुर्वेदविदेकपात्। समावर्तो निवृत्तात्मा दुर्जयो दुरतिक्रमः। दुर्लभो दुर्गमो दुर्गो दुर्वासो दुरारिहा। शुभाङ्गो लोकसारङ्गः सुतन्तुस्तन्तुवर्धनः। इन्द्रकर्मा महाकर्मा कृतकर्मा कृतागमः। उद्भवः सुन्दरः सुन्दो रत्ननाभः सुलोचनः। अर्को वाजसनः शृङ्गी जयन्तः सर्वविजयी। सुवर्णबिन्दुरक्षोभ्यः सर्ववागीश्वरेश्वरः। महाहृदो महागर्तो महाभूतो महानिधः। कुमुदः कुन्दरः कुन्दः पर्जन्यः पावनो अनिलः। अमृतांशो अमृतवपुः सर्वज्ञ सर्वतोमुखः। सुलभः सुव्रतः सिद्धः शत्रुजिच्छत्रुतापनः। न्यग्रोधो औदुम्बरो अश्वत्थः चानुरान्ध्रनिषूदनः। सहस्रार्चिः सप्तजीवः सप्तैधाः सप्तवाहनः। अमूर्तिर्नघो अच्यन्तो भयकृतभयनाशनः। अणुः बृहत्कृशः स्थूलो गुणभृन्निर्गुणो महान्। अधृतः स्वधृतः स्वास्यः प्राज्ञवंशो वंशवर्धनः। भारभृतकथियो योगी योगीशः सर्वकामदः। आश्रमः श्रमणः क्षामः सुपर्णो वायुवाहनः। धनुर्धरो धनुर्वेदो दण्डो दमयिता दमः। अपराजितः सर्वसहो नियन्ता नियमो यमः। सत्त्ववान् सात्विकः सत्यः सत्यधर्मपरायणः। अभिप्रायः प्रियार्हो अर्हः प्रियकृतप्रीतिवर्धनः। विहाय स गतिर्ज्योतिः सुरुचिर्हुतभुगविभुः। रविर्विरोचनः सूर्यः सविता रविलोचनः। अनन्तो हुतभुग्भोक्ता सुखदो नैकजोऽग्रजः। अनिर्विण्णः सदामर्षि लोकधिष्ठानमद्भुतः। सनात सनातनतमः कपिल कपिर्व्ययः। स्वस्तिदः स्वस्तिकृत स्वस्ति स्वस्तिभुक् स्वस्ति दक्षिणः। अरौद्रः कुण्डली चक्री विक्रम्यूर्जितशासनः। शब्दातिकः शब्दसः शिशिरः शर्वरीकरः। अक्रूरः पेशलो दक्षो दक्षिणः क्षमिनां वरः। विद्वत्तमो वीतभयः पुण्यश्रवणकीर्तनः। उत्तारणो दुष्कृतिः पुण्यो दुःस्वप्नाशनः। वीरः रक्षणः सन्तो जीवनः पर्यवस्थितः। अनन्तरूपो अनन्तश्रीः जितमन्युः भयापः। चतुरक्षो गम्भीरात्मा विदिशो व्यादिशो दिशः। अनादिभूर्भुवो लक्ष्मीः सुवीरो रुचिराङ्गदः। जननो जनजन्मादिः भीमो भीमपराक्रमः। आधारनिलयो धाता पुष्पहासः प्रजागरः। ऊर्ध्वगः सत्पथाचारः प्राणदः प्रणवः पणः। प्रमाणं प्राणनिलयः प्राणभृत प्राणजीवनः। तत्त्वं तत्त्वविदेकात्मा जन्म मृत्युजरातिगः। भूर्भवः स्वस्तरुस्तारः सविता प्रपितामहः। यज्ञो यज्ञपतिर्यज्वा यज्ञाङ्गो यज्ञवाहनः। यज्ञभृत् यज्ञकृत् यज्ञी यज्ञभुक् यज्ञसाधनः। यज्ञाङ्कृत यज्ञगुह्यां मन्न मन्नाद एव च। आत्मयोनिः स्वयं जातो वैखानः समगायनः। देवकीनन्दनः सृष्टा क्षितीशः पापनाशनः। शङ्खभृन्नन्दकी चक्री शाङ्क्रधन्वा गदाधरः। रथाङ्गपानिरक्षोभ्यः सर्वप्रहरणायुधः। सर्वप्रहरणायुध ॐ नमः इति। वनमाली गदी शाङ्क्री शङ्खी चक्री च नन्दकी। श्रीमान्नारायणो विष्णुः वासुदेवो अभिरक्षतु। प्रिय मित्रों, आपने यह वीडियो अंत तक देखा है, इसलिए आपका बहुत बहुत आभार। भगवान श्री हरि विष्णु जी की कृपा दृष्टि आप पर सदैव रहे। आशा करती हूँ कि यह वीडियो आपको अच्छी लगी। इस प्रकार के और वीडियोस पाने के लिए कृपया हमारे YouTube channel पवित्र वचन को सब्सक्राइब करें। फिर मिलेंगे अगली वीडियो में। ओम नमो भगवते वासुदेवाय।